भवामित्रो न सेव्यो हृदासुतिर् विभूतद्युम्न एव या उस प्रथा अधाते विष्णो विदुषा चिदर्ध्यस्तोमो यज्ञश्चराध्यो हविष्मता यः पूर्व्यायवेधसे नवीयसे सुमज्जानये विष्णवेदाशति यो जातमस्य महतो महिब्रवल्से दुःश्रवोऽभियुज्यञ्चिदभ्यसल् तमुस्तोतारः पूर्व्यै यथाविद ऋतस्य गर्भं जनुषापि वर्तना आस्य जानन्तो नाम चिद्विवक्तनमहस्ते विष्णो सुमतिं भजामहे तमस्य राजा वरुणस्तमश्विना क्रतुं सचन्दमारुतस्य वेधसा दाधार दक्षमुत्तममहर्विदं रजं च विष्णुः सखिव अपोन्नुते आयो विवाय सचथाय दैव्य इन्द्राय विष्णुः सुकृते सुकृत्तरा मेधा अजिन्वत्रिषधस्थ आय्यमृतस्य भागे यजमानमाभजिल्